ॐ प्रातः स्मरामि ललितावदनारविन्दं बिम्बादरं पृथुलमौक्तिक शोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमतोज्ज्वल पालदेशं प्रातर्भजामि ललिताभुजकल्पवल्ली रत्नाङ्गुलीयलसदङ्गुली पल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु शुनीर्दधानां प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायक पूजनीयं पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यं प्रातस्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयं स्थितिहेतुभूतां विद्येश्वरीं निगमवाक् मनसादिदूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननीं परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितम् पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यम् अनन्तकीर्तिम् ललिताम्बिकायै नमः इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीमद्गोविन्दभगवत्पादः पूज्यशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीललितापञ्चरत्नं सम्पूर्णम्। Thanks for your support. Please share your feedback in the comments. Please don't forget to like, share, and subscribe to my channel.